श्रीकृष्णस्तुति इन्द्र उवाच नमस्ते पुण्डरीकाक्ष सर्वज्ञाति त्रिविक्रम त्रिगुणातीतसर्वेश विश्वस्यात्मा नमस्तु ते त्वं यज्ञस्त्वं वा षट्कारस्त्वमकारऋतुर्हवि त्वमेव सर्वदेवानां पिता माता च केशव अग्रे हिरण्यगर्भस्त्वं भूतस्य समवत त्वमेवैकापतिरसि पुरुषस्त्वं हिरण्मयः पृथिवीन्द्यामि मां देव त्वमेव धृतवानसि आत्मदा फलतो यश्च स देवं जगदीश्वर भवां तच्च त्रिदश प्रकाशं जगताम्पते अङ्गतं च मृत्युश्च छाया तव सनातनं तस्मै देवाय भवते विधेमहविषा वयं हेमवन्त इमे यस्य समनुद्भूता हिरण्मया संरुद्ररसनायस्य वा केशव इमादिशा प्रतिदिशो वायुर्यस्य तवाव्यय तस्मै देवाय भवते विदेम वयं येन त्वया समारूढा पृथिवीरुद्धता पुना स्वर्लोकस्तम्भितो येन त्वया ब्रह्मन् महेश्वर त्वमन्तरिक्षे रजसो वसाना सर्वगोव्यया तस्मै देवाय भवते विधेमहविषा वयं यं क्रन्दसि राजमाने तप्तभासे गुणान्विते अभ्यक्षिताञ्च मनसा अवश्यं श्रीश्च सर्वदा यत्रास्ति सूर उदितो विभाति परमेपदे तस्मै देवाय भवते भवति विधेमहविषा वयं यदापो विश्व ब्रह्ममायं जनार्दना